ॐ मा हरेः ॐ मा त्रिनयनमभिमुखनिः श्रितामिमां य इह पठेत प्रयतश्च सदा द्विजः स भवति धनधान्यपशुपुत्रकीर्तिमानतुलं च सुखं समश्नुते दिवीति दिवीति। त्रिनयनमभिमुखनिः श्रितामिमां य इह पठेत् प्रयतश्च सदा द्विजः स भवति धनधान्यपशुपुत्रकीर्तिमानतुलं च सुखं समश्नुते दिवीति दिवीति। श्रीर्वर्चस्वमायुष्यमारोग्यमा विधात् पवमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। श्रीर्वर्चस्वमायुष्यमारोग्यमा विधात् पवमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। हरेः ॐ मा।